कथायाः नाम मा विचलतु सन्मार्गात्। तिरुवल्लुवरः दक्षिणभारतस्य महान् सत्पुरुषः। निरिच्छा, शान्तवृत्तिः, नितराम् ईशभक्तिः इत्यादि गुणानां मूर्तिः इव तस्य व्यवहारः आसीत्। किन्तु न कोऽपि साधुः दुष्टानां द्वेषात् मुक्तः इति सर्वत्र अनुभूयते। तिरुवल्लुवरः अपवादः न। तस्य नैके शिष्याः तं भक्त्या अनुसर्तुं प्रयत्नशीलाः आसन्। एवं सति तेषाम् एकः कस्मादपि कारणात् गुरोः अपगतः जनेषु गुरुं निन्दति स्म। तिरुवल्लुवरः तु तस्मै न कुपितः कदापि। निन्दाम् अविगणय्य सः ईशचिन्तने तथा सदुपदेशे निमग्नः आसीत्। तेन अन्ये शिष्याः तु अतीव कुपिताः। निन्दाम् असहमानाः ते गुरवे आवेदयन्ति, गुरुदेव सः अत्र भवन्तं शान्तिब्रह्माणं सदैव निन्दति, तेन इतरे जनाः अपि तथैव व्यवहरिष्यन्ति कदाचित्, तथा च प्रक्षोभः उद्भवेत्, भवतः जीवनं संकटग्रस्तं भवेत्। अतः एकवारं तं परुषशब्दैः तर्जयतु कृपया, अन्यथा सः कदापि सन्मार्गं न अनुसरिष्यति। भवतः पुरतः सः छद्मवृत्त्या आचरति, न सः विश्वासार्हः। स्मितवदनः तिरुवल्लुवरः शिष्यान् उपदिशति, यदि तेन सदृशम् अहमपि कठोरं व्यवहरामि, परुषशब्दैः तर्जयामि, तर्हि को भेदः आवयोः? मम वृत्तिः तथैव भवेत् किम्? तथा च अन्ये जनाः न मूढाः, केनापि सह कठोरशब्दाः न प्रयोक्तव्याः, सदैव सद्व्यवहारः आवश्यकः। स्नेहेन वर्धते स्नेहः, दुष्टः प्रेम्णा जेतव्यः। कालान्तरेण सः स्वयम् एव सन्मार्गम् अनुसरेत् निःसंशयम्। अहो गुरूणां महिमा।